गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते अष्टम स्कंधे अथ 10वां अध्यायः। श्री शुकवाच इति दानव दैतेया नाविन्दन्नमृतं नृप युक्ताः कर्मणि यत्ताश्च वासुदेव पराङ्मुखाः साधयित्वामृतं राजन् पाययित्वा स्वकांसुरान् पश्यतां सर्वभूतानां ययौ गरुणवाहनः सपत्नानां परामृद्धिं दृष्ट्वा ते दितिनन्दनाः अमृष्यमाणा उत्पेतुर्देवान् प्रत्युद्यतायुधाः। ततः सुरगणाः सर्वे सुधया पीतयैधिताः प्रतिसंयुयुधुः शास्त्रैर्नारायणपदाश्रयाः। तत्र दैवासुरो नाम रणः परमदारुणः रोधस्युदन्वतो राजन् तुमलो रोमहर्षणः। तत्रान्योन्यं सपत्नास्ते संरब्धमनसो रणे समासाद्य शिभिर्बाणैर्निजघ्नुर्विविधायुधैः शङ्खतूर्यमृदङ्गानां भेरीडमरिणां महान् हस्तेश्वरपत्तीनां नदतां निःश्वनोऽभवत्। रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तयः हयाहयैरिवाश्चैभै संसज्जन्त संयुगे उष्ट्रैः केचिद्भैः केचिद् परे युयुधुः खरैः केचिद् गौरमृगैर्रिक्षैर्द्वीपिभिर्हरिभिर्भटाः गृध्रैः कङ्कैर्बकैरन्ये सेनभासैस्तिमिङ्गिलैः सर्वैर्महिषैः खड्गैर्गोवृषैर्गवयारूढैः शिवाभिराखुभिः केचित् क्रकलासैः ससैर्नरैः बस्तैरेके कृष्णसारैर्हंसैरन्ये च शूकरैः अन्ये जलस्थलखगैः सत्त्वैर्विकृतविग्रहैर्सेनयोरुभयो राजन् विविशुस्ते घृतोग्रतः चित्रध्वजपटैराजन् नाथपत्रैः सितामलैः महाधनैर्वज्रदण्डैर्व्यजनैर्वाह्यचामरैः वातोद्धूतोत्तरोष्णीशैरर्चिभिर्वर्मभूषणैः स्फुरद्भिर्विशदैः शस्त्रैः सुतरां सूर्यरश्मिभिः देवदानववीराणां ध्वजिन्यौ पाण्डुनन्दन रेजतोर्वीरमालाभिर्यादशामिव सागरौ वैरोचनो बलिः सङ्ख्ये सोऽसुराणां चमूपतिः यानं वैहायशं नाम कामगमयनिर्मितं सर्वसङ्ग्रामिकोपेतं सर्वाश्चर्यमयं प्रभो अप्रतर्क्यं निर्देश्यं दृश्यमानं दर्शनम् आस्थितस्तद् विमानाग्रयं सर्वानीकाधिपैर्वृतः बालव्यजनछत्राग्रैः रेजे चन्द्र इवोदये तस्यासन् सर्वतो यानैर्यूथानां पतयोऽसुराः नमुचिः संवरो बाणो विप्रचित्तिर्यो मुखः द्विमूर्धा कालनाभोऽथ प्रतेतिर्हेतिर्बलः शकुनिर्भूतसन्तापो वज्रद्रष्टो विरोचनः हयग्रीवः शङ्कुशिराः कपिलो मेघदुन्दुभिः तारकश्चक्रदृक्शम्भो निशुम्भो
तारकश्चक्रदृक्शुम्भो निशुम्भो जम्भ उत्कलः अरिष्टोरिष्टनेमिश्च मयश्च त्रिपुराधिपः अन्ये पौलोमकालेया निवातकवचादयः अलब्धभागाः सोमस्य केवलं क्लेशभागिनः सर्वे एते रणमुखे बहुशो निर्जितामराः सिंहनादान् विमुञ्चन्तः शङ्खान् दद्मुर्हारवान् दृष्ट्वा सपत्नानुत्सिक्तान् बलभितकुपितो भृशम् ऐरावतं दिक्करिणम् आरूढः शुशुभेश्वराट् यथा स्रवत् प्रश्रवण मुदयाद्रिर्महार्पतिः तस्यासन् सर्वतो देवा नानाबाहध्वजायुधाः लोकपालाः सह गणैर्वायवग्निवरुणादयः तेन्योन्यमभिसंश्रित्य क्षिपन्तो मर्मभिर्मिथः आह्वयन्तो विसन्तोऽग्रे युयुधुर्द्वन्द्वयोधिनः युयुध बलिरिन्द्रेण तारकेण गुहोष्यत वरुणो हेति नायुध्यन् मित्रो राजन् प्रहेतिना यमस्तु कालनाभेन विश्वकर्मामयेन वै संवरो युयुधे त्वष्ट्रा सवित्रा तु विरोचनः अपराजितेन नमुचिर अश्विनो वृषपर्वणा सूर्यो बलश्रुतैर्देवो बाणज्येष्ठैः सतेन च राहुणा च तथा सोमः पुलोम्ना युयुधे नीलः निशुम्भशुम्भयोर्देवी भद्रकाली तरश्विनी वृषा कपिस्तु जम्भेन महिषेण विभावशुः इल्बलः सह वातापिर्ब्रह्मपुत्रैररिन्दम कामदेवेन दुर्मर्ष उत्कलो मातृभिः सह बृहस्पतिश्चोषनसा नरकेण शनैश्चरः मरुतो निवातकवचैः कालेयैर्व बसवो मराः विश्वे देवास्तु पौलोमे रुद्राः क्रोधवशैः सह त एव माजावसुराः सुरेन्द्रा द्वन्द्वेन संहत्य च युध्यमानाः अन्योन्यमासाद्य निजघ्नुरोजसा जिगीषवतीक्ष्णसराशितोमरैः भुसुण्डिभिश्चक्रगदर्ष्टिपट्टिशैः शक्त्युल्मुखैः प्रासपरश्वधैरपि निस्त्रिंशभल्लैः परिघैः समुद्गरैः सभिन्दिपालैश्च शिरांसि चिच्छिदुः गजास्तुरङ्गाः सरथापदातयः सारोः बाहा विविधा विखण्डिता निकृत्य बाहुरुशिरोधराङ्घ्रे छिन्नध्वजेश्वासतनुत्रभूषणाः तेषां पदाघातरथाङ्गचूर्णिता तायोधना दुर्बल उत्थितस्तदा रेणुर्दिशः खं धूमणिं च छादयन् न्यवर्तताश्रकृतश्रुतिभिः परिप्लुतात् शिरोभिरुद्धूतकिरीटकुण्डलैः संरभ्यद्रग्भिः परिदष्टदच्छदैः महाभुजैः साभरणैः सहायुधैः साप्रास्त्रता भूकरभोरुभिर्बभौ कबन्धास्तत्र चोत्पेतुः पतितश्वशिरोक्षिभिः उद्यतायुधदोर्दण्डैराधावन्तो भटान्मृधैः बलिर्महेन्द्रं दशभिस्त्रिभिरैरावतं शरैः चतुर्भिश्चतुरो बाहान् एकेनारोहमार्च्छयत् शताना पततः शक्रस्
तावद्भिः शीघ्रविक्रमः चिच्छेदनिशितैर्भल्लैर्साम्प्राप्तान् हसन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मर्षः शक्तिमाददे तां ज्वलन्तीं महोल्काभां हस्तस्थामच्छिन्नधरी ततः शूलं ततः प्राशं ततस्तोमरमृष्टयः यद् यच्छस्त्रं समादद्यात् सर्वं तदच्छिन्नद् विभुः ससर्जाथासुरीं मायाम् अन्तर्धानगतोऽसुरः ततः प्रादुर्भूच्छैलः सुरानीको परिप्रभो ततो निपेतुस्तर्वो दह्यमाना दवाग्निना शिलाः सटङ्कशिखराश्चूर्णयन्त्यो द्विषद्बलं महोरगाः समुत्पेतुर्दन्दसूकाः सवृश्चिकाः सिंहव्याघ्रवराहाश्च मर्दयन्तो महागजान् यातु धान्यश्च शतशः शूलहस्ताभिवाशसः छिन्धिभिन्दिति वादिन्यस्तथा रक्षो गणाः प्रभो ततो महाघना व्योम्नि गम्भीरपरुषश्वनाः अङ्गारान्मुमुचुर्वातैराहताः स्तनयित्वनवः सृष्टो दैत्येन सुमहान् वह्निः श्वसनसारथिः सांवर्तक इवात्युग्रो विबुधध्वजिनीं धाक् ततः समुद्र उद्वेलः सर्वतः प्रतिदृश्यत प्रचण्डवातैरुद्धूतरङ्गावर्तभीषणः एवं दैत्यैर्महामायैर्लक्ष्यगतिभीषणैः सज्जमानासु मायासु विषेदुः शूरसैनिकाः न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृप त्यातः प्रादुर्भूतत्र भगवान् विश्वभावनः ततः सुपर्णांशकृताङ्घ्रिपल्लवः पिशङ्गवासा नवकञ्जलोचनः अदृश्यताष्टायुधबाहुरुल्लसा श्रीकौस्तुभानर्घ्यकिरीटकुण्डलः तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुर्महिनामहि महीयसा स्वप्नो यथा हि प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विमोक्षणं दृष्ट्वा मृधे गरुणबाहमि भारिबाह आविद्य शूलमहिनोदथ कालनेमिः तल्लीलया गरुडमूर्ध्निपतद् गृहीत्वा तेनाहनन् नृपसवाहमरिं त्रयीधीशः मालीसु माल्यतिबलौ युधि पेततुर्यचक्रेण कृत्य शिरसावथ माल्यवांस्तम् आहत्य तिग्मगदयाहन् दण्डजेन्द्रं तावच्छिरोच्छिन्न दरेर्नदतोरिणाद्यः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां अष्टम स्कन्धे देवासुर संग्रामे दशमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ एकादशो अध्यायः। श्री शुक उवाच अथोऽसुराः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जघ्नुर्भृशं शक्रसमीरणादयः तास्तान् रणेयैरभिसङ्घता पुरा वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छद यदा वज्रं प्रजाहेति चक्रुषुः वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरः स्थितं मनस्विनं सुसम्पन्नं विचरन्तं महामृधे नटवन्मूढमायाभिर्मायेशान्नो जिगीषसि जित्वा बालान् निबद्धाक्षान् नटो हरति तद्धनम् आरुरुक्षन्ति मायाभिरुत्सित्स्रप्स्यन्ति ये दिवं तान् दस्यून् विधुनोम्यज्ञान् पूर्वस्माच्च पदा दधः।
सोऽहं दुर्मायिनस्तेद्ये वज्रेण शतपर्वणा शिरो हरिष्ये मन्दात्मन् घटस्व ज्ञातिभिः सह। बलिरि उवाच संग्रामे वर्तमानानां कालचोदितकर्मणां कीर्तिर्जयो अजयो मृत्युः सर्वेषां स्युरनुक्रमात्। तदिदं कालरशनं जनाः पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र योऽयं पण्डिताः न वयं मन्यमानानाम् आत्मानं तत्र साधनं गिरो वः साधु शोच्यानां गृह्णीमो मर्मताडनः। श्री शुक उवाच इत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहन्दाक्षे पैराहतं पुनः। एवं निराकृतो देवो वैरिणा तथ्यवादिना नामृष्यत तदधिक्षेपं तोत्राहत इव द्विपः। प्राहरत कुलिशं तस्मा अमोघं परमर्दनः शयानोऽन्यपतद् भूमौ छिन्नपक्ष इवाचलः। सखायं पतितं दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्ययात् सौहृदम् सख्युर्हतस्यापि समाचरन् ससिंहवाह आसाद्य गदामुद्यम्य रंहसा जत्रावताड्यच्छक्रं गजं च सुमहाबलः। गदाप्रहारव्यथितो भृशं विहुवलितो गजः जानुभ्यां धरणीं स्पृष्ट्वा कश्मलं परमं ययौ। ततो रथो मातलिना हरिभिर्दशशतैर्वृतः आनीतो द्विपुमुत्सृज्य रथमारुरुहे विभुः तस्य तत्पूजयन् कर्म यन्तुर्दानवशत्तमः शूलेन ज्वलता तं तु स्मयमानो अहन्मृधे। शेहे रुजं सुदुर्मर्षां सत्त्वमालम्ब्य मातलिः इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापाहरच्छिरः जम्भं श्रुत्वा हतं तस्य ज्ञातयो नारदादृशेः नमुचिश्च बलः पाकस्तत्रापेतुस्त्वरान्विताः वचोभिः परुषैरिन्द्रं मर्दयन्तोऽस्य मर्मषु शरैर्वाकिरन्मेघा धाराभिर्विपर्वतं हरीन्दशशतान्याजौ हर्यश्वस्य बलः शरैः तावद्भिरर्दयामास युगपल्लघुहस्तवान्। शताभ्यां मातलिं पाको रथं सावयवं पृथक् सकृत्सन्धानमोक्षेण तदद्भुतं भूदरणे नमुचिः पञ्चदशभिः स्वर्णपुङ्खैर्महेशुभिः आहत्य व्यनदत्सङ्ख्ये सतोय इव तोयदः सर्वतः सरकूटेन शक्रं सरथसारथिं छादयामासुरसुराः प्रावृट्सूर्यमिवाम्बुदाः अलक्षयन्तस्तमतीव बिहुवला विचुक्रुशुर्देवगणाः सहानुगा अनायकाः शत्रुबलेन निर्जिता वणिक्पथा भिन्न नभो यथाण्वे ततस्तुराषाढेषु बद्धपञ्जराद् विनिर्गतः साश्वरथध्वजाग्रणिः बभौ दिशं खं पृथिवीं च रोचयन् स्वतेजसा सूर्य इव क्षपात्ययै निरीक्ष्य प्रतनां देवपरैरभ्यर्दितां रणे उदयच्छदरिपुं हन्तुं वज्रं वज्रधरोरुषा सतेनैवाष्टधारेण शिरसि बलपाकयोः यातीनां पश्यतां राजन् जहार जनयन् भयं नमुचिस्तद्वधं दृष्ट्वा शोकामर्षरुषान्वितः
जिघांसुरीन्द्रं नृपते चकार परमोद्यमम् अश्मसारमयं शूलं घण्टाबद्धेम भूषणं प्रगृह्याभ्यद्रवत् क्रुद्धो हतोऽसीति वितर्जयन् प्राहिणोदेवराजाय निनदन् मृगराडिव तदा पतत् गगनतले महाजवं विचिच्छिदे हरिर्षुभिः सहस्रधा तदा पतद् गगनतले महाजवं विचिच्छिदे हरिर्षुभिः सहस्रधा तमाहनन् नृपकुलेशेन कंधरे रुषान्वितस्त्रिदश पतिः शिरोहरन् न तस्य हि त्वचमपि वज्र ऊर्जितो बिभेद यः सुरपतिनौजसेरितः तदद्भुतं परमतिवीर्यव्रतभित् तिरस्कृतो नमुचि शिरोधरत्वचा तस्मादिन्द्रोऽभिभेच्छत्रोर्वज्रः प्रतिहतो यतः किमिदं दैवयोगेन भूतं लोकविमोहनं येन मे पूर्वमद्रीणां पक्षच्छेदः प्रजात्यै कृतो निविशतां भारैः पतत्रैः पततां भुवि तपः सारमयं त्वाष्ट्रं वृत्रो येन विपाटितः अन्ये चापि बलोपेताः सर्वास्त्रैरक्षत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तो सुरेल्पके नाहं तदा ददे दण्डं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विषादन्तम् आह बागशरीरिणी नायं शुष्कैरथो नार्द्रैर्बधमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैवार्द्रशुष्कयोः अतोऽन्यश्चिन्तनीयस्ते उपायो मघवन् रिपोः तां दैवीं गिरिमाकर्णे मघवान् सुसमाहितः ध्यायन् फेन मथा पश्यद् उपायमुभयात्मकं न शुष्केण न चान्द्रेण जहार न मुचे शिरः तं तुष्टुभुर्मुनिगणा माल्यैश्चावाकिरन् विभुं गन्धर्वमुख्यौ जगतुर्विश्वावसु परावसु देवदुन्दुभयो नेदुर्नर्तक्यो ननृतुर्मुदा अन्येऽप्येवं प्रतिद्वन्द्वान् वायवग्निवरुणादयः सूदयामासुरस्त्रौघैर्मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षिर्नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसङ्क्षयम्। श्रीनारदोवाच भवद्भिरमृतं प्राप्तं नारायणभुजाश्रयैः श्रिया समेधिताः सर्व उपारमत विग्रहात्। श्रीशुक उवाच संयम्य मन्युसंरम्भं मानयन्तो मुनिर्वचः उपगीयमानानुच्चरैर्ययुः सर्वे त्रिविष्टपं ये वसिष्ठारणे तस्मिन् नारदानुमतेन ते बलिं विपन्नमादाय अस्तं गिरिमुपागमन् तत्राविनिष्टावयवान् विद्यमान शिरोधरान् उशना जीवयामास सञ्जीविन्याश्वविद्यया बलिश्चोष्णसा स्पृष्टः प्रत्यापन्नेन्द्रिय स्मृतिः पराजितोऽपि नाखिद्यल्लोकतत्त्वविचक्षणा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुर संग्रामे एकादशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।